ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 38 पाठः गतपाठः प्रवृत्तः। 38 पाठे अस्मिन् सर्वादौ तत्र आम् प्रत्ययवत्क्रियोनुप्रयोगस्य इत्यत्र विशिष्टार्थः कश्चन अस्माभिः ज्ञातः। तत्र उक्तं यत् इह पूर्ववत् इत्यनुवर्त्य वाक्यभेदेन सम्बध्यते। अत्र वाक्यान्तरं कल्प्यते, ततः सूत्रार्थः पूर्तिं प्रति नीयते। नाम पूर्ववत् इत्यस्य अनुवृत्तिद्वारा इदं सर्वं सिद्ध्यति इति। तर्हि किं नाम पूर्ववदेव आत्मनेपदं न तु तद्विपरीतम् इति। एवं खलु? तत्र आम् यस्याः प्रकृतेः विहितः सा प्रकृतिः यदि आत्मनेपदिनी अथवा तत्प्रकृतिरूपः धातुः यदि आत्मनेपदी तर्हि क्रियधातोरपि आत्मनेपदसंज्ञकः प्रत्यय एव भवति। यदि तु आम् प्रकृतिः धातुः परस्मैपदी तर्हि परस्मैपदसंज्ञक एव प्रत्ययः तत्र भवति इति अर्थः तत्र अस्माभिः विशिष्टः अर्थः अस्य सूत्रस्य दृष्टः। अत एव एषा च स्पष्टता तत्र प्राप्ता यत् इन्दाञ्चकार इति कर्तृकेऽपि फले तं न भवति, नाम आत्मनेपदसंज्ञकः प्रत्ययः न भवति इति। सम्यक्। ततः लिटस्तजयोरेशिरेच् इति अग्रिमं सूत्रम् अस्माभिः पठितम्। सूत्रस्य अर्थः दृष्टः। लिडादेशयोः तजयोः एष इरेच् एतौ स्तः, नाम इत्येतौ द्वौ आदेशौ भवतः क्रमशः। तस्थाने एष, झस्थाने इरेच्। तत्र ग्रन्थकारेण सूत्रकारस्य समर्थनं कुर्वता एष इत्यत्र एकारोच्चारणफलम्, इरेच् इत्यत्रापि च एकारोच्चारणफलं विशेषेण उक्तम्। तत्र उक्तम् एकारोच्चारणं ज्ञापकं तङादेशानां टेरेत्वन्न इति। एतदर्थम्। तेन डारौरसान्न, नाम डारौरस् एते ये आदेशाः तेषाम् एत्वन्न भवति इति उक्तम्। तदनन्तरं कृ ए इत्यवस्थायां सार्वधातुकार्धधातुकयोः इत्यनेन गुणः प्राप्तः भवति। स च गुणः तत्र क्ङिति च इत्यनेन सूत्रेण बाधनीयः, नाम निषेधः तस्य वक्तव्यः। परन्तु क्ङिति च इत्यस्य प्रवृत्तिः तदैव यदि तत्सूत्राय अपेक्षितानि निमित्तानि परतः लभ्येरन्। प्रकृते गित् कित् ङित् इत्येतेषु यः कोऽपि परतः नास्ति। अतः तत्र असंयोगाल् लिट् कित् इति यत् सूत्रं
तेन सूत्रेण असंयोगात् परः अपि लिट् कित् स्यात् इति उच्यते। असंयोगात् परतः वर्तते अपि लिट् एषः ए इति, तस्य किद्वद्भावः भवति। अतः ङिति च इति इत्यस्य प्रवृत्त्या तत्र गुणो न भवति। सार्वधातुकार्धधातुकयोः इत्यस्य प्रवृत्तिः न भवति। कृ इत्यत्र विद्यमानः ऋवर्णः तथैव तिष्ठति यथा अस्ति। ततः अत्र इदमपि विचारितं यत् सार्वधातुकमपि इत्यनेन ङिदोद्भावः न भवितुमर्हति। कुतः? यतोहि सार्वधातुकम् इति संज्ञा यस्य वर्तते तस्य एव अपितः ङिदोद्भावः तेन सूत्रेण उच्यते। स च ङिदोद्भावः अत्र नैव शक्यः। ततः पुनः तत्र एकस्याः समस्यायाः परिहारः कृतश्चेत् समस्यान्तरम् अस्माभिः पुरतः लक्षितम्। तत्र उक्तं यत् द्वित्वात् परत्वात् यण् प्राप्तः भवति। द्वित्वात् परत्वात् यणि प्राप्ते नाम लिटिधातुरनभ्यासस्य इति सूत्रापेक्षया इको यणचि इत्यनेन यण् प्राप्तो भवति। इको यणचि इति यण् प्राप्तश्चेत् तर्हि द्वित्वादिकं न स्यात्। स्याद् यदि तर्हि अपि इष्टं न लभ्येत, अनिष्टानि रूपाणि लभ्येरन्। एवं किल। ततः अस्य यणः अत्र प्रवृत्तिः न भवतु, द्वित्वस्य एव प्रवृत्तिः भवतु। तदर्थम् अस्माभिः अग्रे सूत्रमारब्धं द्विर्वचने ची इति। सूत्रस्य अर्थः दृष्टः। द्वित्वनिमित्ते अचिपरे अचः आदेशः न स्यात् द्वित्वे कर्तव्ये इति अस्य सूत्रस्य अर्थो दृष्टः। ततः तत्र नाम यः एधां कृ ए इत्यवस्थायां कृ इत्यस्य स्थाने यः परनिमित्तः यणादेशः प्राप्यमाणः आसीत् तस्य यणादेशस्य निषेधः प्रकृते अस्माभिः कृतः। यद्यपि व्याख्यागताः सर्वेपि विचाराः द्विर्वचनेचि इति सूत्रे उक्ताः तेन अस्माभिः दृष्टाः वर्तन्ते, ते द्रष्टव्याः वर्तन्ते। किञ्च एधाञ्चक्रे इत्यादीनां रूपाणां सिद्ध्यर्थम् इतोपि केचन सिद्धान्ताः तत्र श्रोतव्याः वर्तन्ते। एकं सूत्रञ्च इतोपि पठनीयं वर्तते। तत्र तावत् द्विर्वचनेचि इत्यस्य सूत्रस्य यः अर्थः विहितः तत्र अनुवृत्त्या यानि पदानि लब्धानि तत्र द्वित्वनिमित्ते इत्यस्य आवर्तनं क्रियते। किञ्च सूत्रे एव विद्यमानानि यानि पदानि सन्ति तेषां प्रयोजनं भिन्नं भिन्नं दलं पुरस्कृत्य व्याख्यात्रा प्रस्तूयमानं वर्तते। अतः तत्र प्रयोजनविषये एव चर्चा क्रियमाणा वर्तते। नाम दलप्रयोजनं नाम द्विर्वचनेचि इत्यत्र यानि पदानि सूत्रार्थे वा सूत्रे वा श्रूयन्ते तानि कुतः। गतपाठस्य अन्ते
व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। आदौ तावत् एवञ्च द्वित्वे कर्तव्ये सति इत्यपि लभ्यते, तदाह द्वित्वनिमित्ते अचि इत्यादिना इति सूत्रार्थः परिचायितः व्याख्यात्र। ततः उक्तं द्वित्वे कर्तव्ये सति इत्युक्तेः कृते द्वित्वे चक्रे इत्यादौ यणादयो न भवन्ति, अन्यथा तु न स्युः। द्वित्वनिमित्तस्य अचस्सत्वात् इति पठित्वा तदनन्तरं द्वित्वनिमित्ते इति कुतः उक्तम्? तत्र इति द्वित्वनिमित्ते इति किम् इति प्रश्नम् उद्भावितवान् व्याख्याता। अस्य प्रश्नस्य नाम द्वित्वनिमित्ते इति कुतः उक्तं सूत्रार्थकरणसमये, निमित्तत्वं तत्र कुतः आश्रितं, तस्य प्रयोजनम् इदानीम् अस्माभिः पठनीयं वर्तते। द्वित्वनिमित्ते इति कुतः उक्तमिति जिज्ञासायाः उत्पादनं यावदेव अस्माभिः गते पाठे पठितम्। अयञ्च अस्माकं क्रमे गुहादिप्रकरणस्य तत्र 36तमः पाठः प्रवृत्तः। अधुना तावत् गुहादिप्रकरणस्यास्य अस्माकं क्रमे तत्र नैव गतपाठः 38 पाठः आसीत्, अधुना तावत् 39 पाठः अग्रे आरब्धो भवति। आरम्भे अपि मया यदि सङ्ख्यायां दोषः आचरितः तां परिष्कुर्वन्तु। एषः पाठः 39 पाठः अर्थात् 39 पाठः अस्माकं क्रमे अधुना आरब्धो भवति। तत्र द्वित्वनिमित्ते इति किम् इति यत् पृष्टं तस्य समाधानत्वेन उच्यते दुद्यूषति इति। सम्यक् दुद्यूषति इत्यत्र अस्य सामान्येन रूपसिद्धिः अस्माभिः द्रष्टव्या। अत्र इडागमविकल्पेन द्विविधं रूपं भवति। इडागमाभावपक्षे दुद्यूषति इति रूपं सिद्धं भवति। दिवधातोः सन् प्रत्ययः विधीयते। दिवधातोः च यः वकारः वर्तते तस्य ऊठ् इति आदेशो भवति। एवं खलु? दि ऊ सन् ततः यण् भवति। दि इत्यत्र यः इकारः वर्तते तस्य स्थाने यण् भवति। ऊठः ऊकारः यदा परतः भवति तदा। द्यू स धातोः द्वित्वं द्युद्यु स। हलादिशेषः दुद्यु स, अभ्यासः ह्रस्वः दुद्यु स दुद्यू स। सकारस्य षत्वं भवति दुद्यूषा। सम्यक् अत्र लाघवेन मया प्रक्रिया उक्ता। तत्र ऊठ् इति विधानं यद् भवति तद् छो षूडनुनासिके इति एकं सूत्रं भवति, तेन भवति। सम्यक्। तर्हि तत्र दुद्यूष इत्यस्य सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति। ततः लडादिषु कृतेषु दुद्यूषति इति रूपं सिद्धं भवति। अत्र द्वित्वनिमित्ते इति किमर्थं द्विर्वचनेचि इत्यत्र उक्तं तस्य स्पष्टता भविष्यति अग्रिमस्य विवरणस्य पठनेन। स्पष्टतया इदन्दलप्रयोजनं ज्ञातं भवतु। नाम सूत्रार्थकरणसमये द्वित्वनिमित्ते अचि इति उक्तं, द्वित्वनिमित्ते इत्युक्तं। तत् कुतः उक्तं सा स्पष्टता अत्रैव जाता भवतु, येन पठिष्यमाणप्रकरणेषु अस्माकं किञ्चन सौकर्यं भवेत्। तत्र अग्रे उक्तं
दिवधातोः सनि एवं खलु दिवधातोः अस्माभिः सन्विहितः केन धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रम् अग्रे पठिष्यते सन्नन्तप्रकरणे। कथयति द्वित्वात् परत्वात् ऊढीकृते नाम द्वित्वात् नाम आदौ द्वित्वं भवतु वा ऊढ् भवतु वा इति चेत् परत्वात् आदौ अत्र ऊढ् एव भवति। ऊढीकृते कथयति द्वित्वात् प्राक् यण् भवति नाम ऊढः अनन्तरम् अर्थात् दि ऊ सन् इत्यवस्थायां द्वित्वात् पूर्वं प्रकृते यण् एव भवति। अत्र एधाञ्चक्रे इतिवत् द्वित्वात् पूर्वं यण् न प्रवर्तते परन्तु द्वित्वमेव आदौ प्रवर्तते द्विर्वचने चि इति सूत्रद्वारा। प्रकृते तु न तथा। प्रकृते तु द्वित्वात् प्राक् यण् भवत्येव। कुतः? तत्र द्वित्वनिमित्ते एवं खलु नाम द्वित्वनिमित्ते इति कस्य विशेषणम्? अचि इत्यस्य विशेषणं भवति। एवं किल प्रकृते द्वित्वाय निमित्तं भवति कारणं भवति यः अच् सः परतः नास्ति। एवं खलु तदेव अग्रे कथयति व्याख्याता। तथा च द्यू इत्यस्य द्वित्वे दुद्यूषति इति सिद्ध्यति। तच्च कथं सिद्ध्यति तदस्माभिः साधितमेव अस्ति। एवं खलु कथयति द्वित्वे कर्तव्ये यणो निषेधे तु एवं खलु नाम यदि अत्रापि द्वित्वे कर्तव्ये एधाञ्चक्रे इत्यादिवत् यणः निषेधः उक्तः तर्हि तु दिद्यूषति इति अभ्यासे इकारः एव श्रूयेत। एवं खलु नाम यणः निषेधः आदौ द्वित्वं तर्हि तत्र ऊढः विधानानन्तरं दि इत्यस्य द्वित्वं भविष्यति। दि दि उ स एवं खलु तदनन्तरं यण् दि द्यू स दिद्यूस इति। परन्तु तथा न। प्रयोगः तु कथमपेक्षितः? दुद्यूषति इति। सम्यक् कथयति द्वित्वे कर्तव्ये यणो निषेधे तु दिद्यूषति इति अभ्यासे इकारः एव श्रूयेत। परन्तु अभ्यासे अत्र उकारः अपेक्षितः। दु तस्य ह्रस्वः भवति पश्चात् ह्रस्वः इति सूत्रस्य इति सूत्रं पूर्वं पठितं वर्तते अस्माभिः। सन्नन्तप्रक्रिया या वर्तते तां तु वयम् अग्रे पठिष्यामः। सम्यक् कथयति न तु उकारः परन्तु उकारस्य श्रवणं न भविष्यति। सम्यक् कथयति द्वित्वनिमित्ते इत्युक्तौ तु द्वित्वनिमित्ते इति यदि नोच्येत तर्हि दोषः भवति स्म। अत्र अभ्यासे इकारश्रवणमेव भवति स्म, उकारश्रवणं न भवति स्म। द्वित्वनिमित्ते इत्युक्ते तु नाम द्वित्वनिमित्ते इति यदि कथयामः तर्हि तु ऊठी परे नाम ऊठ् परतः भवति। द्वित्वात् प्राक् यणो न निषेधः। एवं खलु द्वित्वादपि पूर्वं यणः निषेधः भवितुं नार्हति। कुतः? ऊठः द्वित्वनिमित्तत्वाभावात्। एवं खलु नाम ऊठी विद्यमानः यः अच् वर्तते सः अच् परतः अस्ति अङ्गीकुर्मः परन्तु द्वित्वनिमित्तं न भवति अयम् अच्। द्वित्वं प्रापयेत् द्वित्वं कुर्यात् तदर्थं निमित्तं न भवति। यतोहि अस्य लिट्त्वं नास्ति। लिट्त्वं खलु अपेक्षितं। लिटिधातोरनभ्यासस्य तेन किल अच्त्वं विधीयते। अयं तु धातोः अवयवभूतः यः वकारः तस्य स्थाने ऊठ् नाम तत्र ठकारस्य इति संज्ञा भवति तस्य स्थाने ऊठ् रूपेण विहितः वर्तते। द्वित्वाय तन्निमित्तं न भवति।
यदि तु सूत्रे द्वित्वनिमित्तमिति न उच्येत अचिपरे इत्येव उच्येत तर्हि यस्मिन् कस्मिन्नपि अचिपरतः तत्र यणादिकार्यस्य असिद्धिः भवति स्म। तस्मात् दुद्यूषति इत्यत्र यण न प्रवर्तते स्म। आदौ द्वित्वमेव प्रवर्तते स्म। अतः परतः अच अवश्यं तादृशः भवेदेव यः द्वित्वस्य कृते कारणं भवेत्। यमाश्रित्य यमचमाश्रित्य यम् अचम् आश्रित्य तत्र द्वित्वस्य प्रसक्तिः जायमाना भवति भवेत्। तादृशः एव अच परतः अपेक्षितः। ऊढः अच उ तु द्वित्वाय कारणीभूतः न भवति इति अत्र कथनाभिप्रायः। एवञ्च प्रकृते अस्माभिः द्वित्वनिमित्ते इत्यस्य किं प्रयोजनम् इति श्रुतम्। आगते काले अनेकस्मिन् स्थले अग्रे तस्य प्रयोजनम् अस्माकं पुरतः उपस्थितं भविष्यति। अतः तावत् यदि शक्यं तर्हि स्मरामः, न शक्यं तर्हि पुनः स्मृत्वा वा तत्र स्पष्टीकरिष्यामः विषयं। सद्यः सकृदत्र अवगतं तर्हि पुनः अवगमने क्लेशः विलम्बो वा न भविष्यति इति अस्ति तत्र विषयः। सम्यक्। इति तु द्वित्वनिमित्ते इत्यस्य प्रयोजनम् उक्तं, यच्च अचि इत्यस्य विशेषणं भवति इति। इदानीम् अचि इति कुतः उच्यते इत्येतस्मिन् विषये विचारः क्रियते। द्वित्वनिमित्ते अचि परे इति खलु उक्तम्। अचि तत्र सप्तम्यन्तं भवति। अतः तत्र अचि एतदर्थमुक्तं येन जे गृह्यते इत्यादीनां रूपाणां सिद्धिः निर्विघ्नतया भवतु इति। तदेव व्याख्याता कथयन्नस्ति। अचि इति किं जे गृह्यते इति कथयन्नस्ति। समीचीनम्। एवञ्च तत्र जे गृह्यते इत्यस्य यङन्तस्य प्रयोगस्यापि सामान्येन नाम सरलतया बहु अगाधतया अन्तः प्रविश्य न सामान्येन अत्र रूपसिद्धिः अस्माभिः ज्ञेया। तत्र घ्रा इति धातुः भवति। तस्मात् यङ् प्रत्ययः क्रियते। घ्रा य यङि परतः एकं सूत्रं भवति ईघ्राद्मोः। तेन घ्रा इत्यत्र यः आकारः श्रूयते किल तस्य आकारस्य स्थाने ईकारः नाम दीर्घः ईकारः विधीयते। किमायातं घ्रीय यङ् प्रत्ययविधानञ्च यङन्तप्रकरणे पठिष्यते। तत्रापि धातोरेकाचो हलादेः क्रिया समभिहारेयम् इत्यनेन सूत्रेण। तच्च प्रकरणं सुदूरं वर्तते। समग्रापि दशगणीयसमापनिः। तदनन्तरं ण्यन्तप्रकरणं सन्नन्तप्रकरणं ततः ञन्तप्रकरणम् अग्रे आगमिष्यति। भवतु नाम। परन्तु अस्माकं तावत् सामर्थ्यमस्ति यद्वयं प्रकृते दलप्रयोजनानि अवगन्तुं सामान्येन वा यङन्तपरिचयम् आवहमः। यङन्तस्य च रूपस्य वयं सामान्येन अवगमनं कर्तुं शक्नुमः नाम रूपसिद्धेः अवगमनं कर्तुं शक्नुमः। तर्हि घ्रीय इति आयातं किल द्वित्वं घ्रीघ्रीय हलादिशेषः घीघ्रीय
अभ्यासे चर्चा जिघ्रीय ह्रस्वः जिघ्रीय तत्र गुणोऽयं लुकोः इत्यनेन अभ्यासगुणः जेघ्रीय इत्येतस्य नामधातुत्वं सम्पद्यते नाम क्षन्तव्यः यङन्तधातुत्वं सम्पद्यते सनादिधातुत्वं वा सम्पद्यते नामधातुः इति न सनादिः धातुः अयं सम्पद्यते सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति ततः तत्र धातुसंज्ञायां तत्र लडादिषु कृतेषु नाम लट् इति पिशपि गुणे पररूपे लट् इति पिशपि पररूपादिषु च कृतेषु तत्र जेघ्रीयते इति रूपं सिद्धं भवति यङन्ताच्च तावत् सर्वदा अपि आत्मनेपदसंज्ञकः प्रत्ययः एव भवति सम्यक् ततः तत्र उच्यते अत्र घ्राधातोः यङि द्वित्वात् प्राक् ईघ्राद्मोः इति ईकारादेशः न निषिध्येत इति न निषिध्यते इति एवं खलु नाम प्रकृते अस्माभिः किं कृतं जेघ्रीयते इत्यस्य रूपसिद्धिः यथा दृष्टा अथवा श्रुता आदौ अस्माभिः ईत्वमेव कृतं तदनन्तरं तत्र द्वित्वादीनि कार्याणि कृतानि जेघ्रीय इति रूपं साधितं नाम जेघ्रीय इति सनादिधातुः साधितः जेघ्रीय इति सनादिः धातुः यदि साधनीयः तर्हि तत्र अस्माभिः नूनमेव द्वित्वात् पूर्वम् ईघ्राद्मोः इत्यनेन ई इति आदेशः कर्तव्यः एव अन्यथा अभ्यासे एकारः कथं लब्धः सः न लभ्येत ईकारकारणादेव खलु सः एकारः अस्माकं लब्धः तच्च अस्माभिः सामान्येन प्रक्रियायां दृष्टं तर्हि अत्र किमुच्यते अत्र घ्राधातोः यङि द्वित्वात् प्राक् नाम द्वित्वात् पूर्वम् ईघ्राद्मोः इति प्रवर्तते कथं इति ईकारादेशः न निषिध्यते नाम तस्य निषेधो न भवति केन द्विर्वचने च इत्यनेन कुतः यतोहि तत्र अचि इति उक्तम् अत्र द्वित्वाय निमित्तं परतः अस्ति किं यङि परतः संज्ञोः इत्यनेन द्वित्वं भवति परन्तु द्वित्वनिमित्तं यः वर्तते यङ प्रत्ययः सः अजादिः नास्ति अतः द्विर्वचने चित्यस्य प्रवृत्तिः अत्र न भवति अतः ईकारादेशात् पूर्वम् अत्र द्वित्वं न प्रवर्तते अपि तु ईघ्राद्मोः इत्यनेन ईकारादेश एव प्राक् प्रवर्तते इति भावः सम्यक् ततः ईत्वस्य द्वित्वनिमित्तक नाम तदेव स्पष्टीकरणं कुर्वन्नस्ति तत् स्पष्टीकरणं मया सरलैः वचोभिः उक्तमेव पुनरपि पश्यामः ईत्वस्य द्वित्वनिमित्तयं निमित्तकत्वे अपि नाम ईत्वं यद् वर्तते तस्य द्वित्वनिमित्तयं निमित्तकत्वे अपि नाम द्वित्वस्य निमित्तभूतः यः वर्तते यं तन्निमित्तकत्वं ईत्वस्यापि वर्तते नाम ईत्वं विधातुं सः यं न ईत्वं विधातुमपि निमित्तं भवति सः यं द्वित्वायापि निमित्तं भवति सः यं कथयति द्वित्वनिमित्त अजनिमित्तकत्वाभावात् एवं खलु नाम द्वित्वाय निमित्तभूतः वर्तते यं अङ्गीकुर्मः परन्तु अजादिः नास्ति सः अस्माकं कृते तु द्वित्वनिमित्ते अचिपरतः नाम तादृशः प्रत्ययः परतः अपेक्षितः यः अजादिः वा अज्रूपो वा भवतु इति
सम्यक्। तत्रैव निषेधः प्रवर्तते तत्र यणः यणादिकार्यस्य द्वित्वस्य च प्रवृत्तिः भवति। यतोहि सर्वविधे अपि प्रत्युदाहरणे चर्च्यमाने अथवा सर्वविधे अपि दलप्रयोजने चर्च्यमाने अस्माभिः अस्माकम् अवधानं यदर्थम् अस्माभिः दुर्वचने चेति सूत्रम् आरब्धं वर्तते ततः नापसारणीयम्। यदाञ्च कृ ए इत्यत्र ण्यण न भवेत्, द्वित्वं भवेत्, तदर्थं दुर्वचनेचि इति वक्तव्यं। परन्तु दुर्वचनेचि इत्यत्र यः सूत्रार्थः लब्धः, यानि च दलानि नाम यानि तत्र पदानि वर्तन्ते तत्र विद्यमानस्य एकैकस्यापि पदस्य अस्माभिः तत्र प्रयोजनम् अस्ति अवलोक्यमानं। सम्यक्। एवञ्च अचि इति कुतः उक्तं तस्यापि विषयः स्पष्टः जातः। जे गृह्यते इत्यादिषु द्वित्वमादौ न प्रवर्तेत, अतः अचि इत्युक्तम्। इदानीं सूत्रार्थकरणवेलायाम् अस्माभिः तत्र उक्तम् अचः आदेशः न स्यात् इति। तस्य च अनुवर्तनम् अचः परस्मिन् पूर्वविधौ इत्यस्मात् प्रकृते कृतं। सम्यक्। तर्हि अचः इति कुतः उच्यते? सूत्रार्थकरणसमये यदुक्तं द्वित्वनिमित्ते अचिपरे अच आदेशो न स्यात् द्वित्वे कर्तव्ये इत्युक्तं। तद्विषये अधुना अत्र चर्चा क्रियमाणा वर्तते। एवं खलु? तत्र उच्यते अचः किम् असूषुपत् इत्युच्यते। कः प्रयोगः? असूषुपत्। अयं प्रयोगः अत्र सामान्यतया अस्माभिः अवगन्तव्यः वर्तते। तत्र स्वपधातोः ण्यन्तात् लुङि इदं रूपं भवति। स्वपिति इत्यस्य णिचि नाम ण्यन्तं रूपं लटि भवति, स्वापयति। लुङि असूषुपत् इति प्रयोगः भवति। सम्यक्। प्रकृते स्वप् नाम ञ्ष्वप् इति धातुः भवति, तस्य स्वप् इति अवशिष्यते धात्वादेशः इत्यादिकं सर्वं विधाय। तत्र स्वप् धातोः णिच् ततः लुङ् च्लि च्लेः चङ् इत्यादिकं सर्वं भवति। एवं किल? धातोः सम्प्रसारणं भवति। एवं खलु? स्वप् णिच् सम्प्रसारणं च केन? स्वापेश्चङि नाम चङ् परतः अत्र आगच्छेत् तदा एव सम्प्रसारणं भवति। एवं खलु? च्लेः च चङ् इति आदेशः भवति। णिश्रीदुसृभ्यः कर्तरि चङ् इत्यनेन। तच्च सर्वं सविस्तरम् अस्माभिः अग्रे पठिष्यते। सम्यक्। सम्प्रसारणे सति स उ अप सम्प्रसारणाच्च पूर्वरूपम् उकाराकारयोः पूर्वरूपं भवति। स उ प सुप् इति लभ्यते। अस्य द्वित्वादिकं भवति। अडागमः असुप् सुप् इ अत इ अर्थात् णिच् अ अर्थात् चङ् त अर्थात् तिपः सकाशात् लब्धः त इति अर्थात् इतश्च इत्यनेन इकारस्य लोपो भवति इति भावः। ततः नाम इटः अपि लोपः भवति। अनिडादौ आर्धधातुके परे णेर्लोपः भवति णेरणिटि इत्यनेन। तदपि अग्रे पठिष्यते। तर्हि असु नाम असुसु पत् इति आयाति। द्वितीयस्य सकारस्य षत्वं भवति। प्रथमः यः सकारोत्तरवर्ती उकारः वर्तते तस्य स्थाने दीर्घः भवति, दीर्घो लघोः। असुषुपत् इति रूपं सिद्धं भवति स्वप्धातोः ण्यन्तात् लुङि। सम्यक्।
अस्य रूपसिद्धिविषये अस्माभिः सामान्येन ज्ञातम्, अतः अचः किम् इति यदुक्तं द्विर्वचने चेत्यत्र सूत्रार्थकरणवेलायाम् अचः परस्मिन् बहुविधो इत्यतः अचः इत्यस्य अनुवृत्त्या, एवं खलु। तस्य प्रयोजनं तु ज्ञातव्यं वर्तते। अत्रापि भवद्भिः अवधानं कृतं स्यात्, द्वित्वात् पूर्वम् अस्माभिः सम्प्रसारणं कृतम् इति अवधानं कृतं स्यात्। यदि द्वित्वात् पूर्वं सम्प्रसारणं न स्यात् तर्हि अपेक्षितम् असुषुपत् इति रूपं नैव लभ्यते स्म। कथयति इह स्वापेश्चङि द्वित्वात् प्राक्, स्वापेः नाम स्वप् धातुः यः वर्तते तत्र णिजन्तः, सः अत्र स्वाप् इत्यनेन गृह्यते। स्वापेः स्वापि इत्यनेन गृह्यते, एवं खलु। कथयति द्वित्वात् प्राक् स्वापेश्चङि इति वकारस्य सम्प्रसारणं न निषिध्यते, नाम द्वित्वात् प्राक् वकारस्य सम्प्रसारणम् अत्र न निषिध्यते, परन्तु भवत्येव, नाम आदौ द्वित्वं न भवति, आदौ सम्प्रसारणमेव भवति इति भावः। द्वित्वं तु यदि पूर्वं जातं तर्हि अभ्यासे वकारस्य श्रवणं स्यात्, अनिष्टं रूपं स्यात् इति भावः। कथयति नाम सम्प्रसारणं न निषिध्यते, कथयति तस्य अजादेशत्वाभावात्, एवं खलु। नाम प्रकृते अस्माभिः विचार्यमाणं कुतः अचः इति, एवं खलु। द्वित्वनिमित्ते अचिपरे अचः आदेशः न अचः आदेशः न स्यात् द्वित्वे कर्तव्ये इति खलु उच्यते। तर्हि तत्र प्रकृते अचः आदेशः नास्ति, कः उ इति सम्प्रसारणत्वेन यः लब्धः, तर्हि कस्य आदेशः वर्तते? भोः, यस्य आदेशः कृतः सः तु यणवर्णः वर्तते, सः कः? वकारः। सर्वदा अपि वकारस्य स्थाने आदेशो भवति। एवम् इदम् एवमेव वक्तव्यमासीत्, सर्वदा अपि यणः स्थाने इक् इति सम्प्रसारणं भवति, इग्यणः सम्प्रसारणं। यणवर्णास्तु कथञ्चिदपि अच्त्वं न भजन्ते, वा न वा? अतः यणवर्णाः अच्त्वं न भजन्ते, प्रकृते विद्यमानः यः वकारः वर्तते सोऽपि अच् नास्ति, अतः तस्य स्थाने विहितः यः आदेशः सोऽपि आदेशः अजादेशो न भवति इति, एवं किल। तस्मात् प्रकृते द्वित्वस्य नाम पूर्वमेव प्रवृत्तिः न भवति, परन्तु सम्प्रसारणम् आदौ भवति इति भावः। अग्रे कथयति ततश्च कृते सम्प्रसारणे सुप् इत्यस्य द्वित्वे इति जातमस्ति मम पुस्तके, भवतामपि यदि एषः टङ्कणदोषः जातः वर्तते तर्हि शक्यः अपाकर्तुम्, यदि तु न तर्हि तु नास्ति क्लेशः। अस्तु, कथयति ततश्च कृते सम्प्रसारणे सुप् इत्यस्य द्वित्वे, नाम सुप् नाम धातुः नाम यः मूलतः स्वप् इति धातुः आसीत्, तस्य सम्प्रसारणानन्तरं सुप् इति या स्थितिः लब्धा तद्विषये उच्यमानं वर्तते। सुप् इत्यस्य द्वित्वे अभ्यासे उकारस्य श्रवणं भवति, नाम अभ्यासे विद्यमानः यः उकारः तस्य श्रवणं भवति इत्यर्थः। अग्रे कथयति नाम सम्प्रसारणं यदि आदौ न स्यात्, द्वित्वं यदि आदौ स्यात् तर्हि किं स्यात् तदेव कथयति। सम्प्रसारणे निषिद्धे तु स्वप् इत्यस्य द्वित्वे अभ्यासे उकारः न श्रूयेत, एवं किल। असुषुपत् इत्यत्र अभ्यासे उकारः श्रूयते खलु, तस्यैव दीर्घः अस्माभिः कृतः भवति अत्र, दीर्घो लघोः इत्यनेन, तस्य श्रवणं न स्यात्, अनिष्टम् एव तत्र श्रुतं स्यात्, एवं खलु। असशुपत् इति किमपि स्यात्, सकारस्य एव तत्र अवशेषत्वात्, एवं खलु। नाम उकारस्य श्रवणं न स्यात्। कथयति एवञ्च प्रकृते यणादेशात् प्राक्, प्रकृते नाम क्व? एधान्
कृ ए पुनः तत्रैव नाम यः मुख्यतया विषयः आरब्धः वर्तते पुनः तं विषयं प्रत्येव आगच्छन्नस्ति व्याख्याता। कथयति एवञ्च प्रकृते यणादेशात् प्राक् लिटिधातोरनभ्यासस्य इति द्वित्वे। एवं किल नाम यणादेशः आदौ न भवति परन्तु द्वित्वमेव आदौ भवति। केन? द्विर्वचनेचि इत्यनेन। द्वित्वनिमित्ते अचिपरतः अचिपरे अच आदेशो न स्यात् द्वित्वे कर्तव्ये इति भावः। सम्यक् कथयति एवञ्च प्रकृते यणादेशात् प्राक् लिट्धातोः इति द्वित्वे कृ कृ ए इति स्थिते नाम द्वित्वमादौ भवति। अतः कृ कृ ए इति यद्यपि एधाम् इत्यपि योजनीयम्। एवं तु मुख्यं कार्यं यत्र वर्तते तत्रैव कथयन्नस्ति यद्यपि तत्र एधाम् इत्यपि योजनीयम्। आं प्रकृत्यन्तं भागमपि योजयेम अत्र। अतः एधां कृ कृ ए इति स्थिते नाम इत्यवस्थायां तत्र सूत्रम् आरभ्यते। तच्च सूत्रम् इत्थं वर्तते नाम अग्रिमं कार्यं। यतोहि लक्ष्यं किमस्ति? एधां चक्रे। तच्च लक्ष्यम् एतावता न सिद्धम् अस्ति। अतः सूत्रं तत्र आरभ्यते। सूत्रञ्च वर्तते एवम् उर्त् इति। वयं पश्यन्तः स्मः सूत्रमिदं सप्तमाध्यायस्य चतुर्थपादस्य षड्षष्टितमं सूत्रं भवति। सम्यक् सूत्रस्य पदच्छेदः इत्थं भवति उः अत् इति। एवं किल उः इति यथा उरुण्डपरः इत्यत्र षष्ठीविभक्तेः एकवचनम् उः इति पूर्वं पठितं किल सन्धिप्रकरणे, तद्वत् अत्रापि उः इत्यस्य ऋ इत्यस्य षष्ठीविभक्तेः एकवचनम् उः इति भवति। तत्रापि उरुणपरः इत्यत्रापि मूलशब्दः ऋ इत्येव, तस्य षष्ठ्यन्तं नाम षष्ठीविभक्तेः एकवचने उः इति भवति। एवं खलु अग्रे उच्यते उः अत् इति छेदः। कथयति ऋ इत्यस्य उरिति षष्ठ्येकवचनम्। एषा च स्पष्टता अस्माभिः उक्ता एव प्राप्ता एव च। अग्रे कथयति अत्र लोपोऽभ्यासस्य इत्यस्मात् अभ्यासस्य इत्यनुवर्तते। सम्यक् तत्र कथयति अग्रे अङ्गस्य इति अधिकृतम् नाम अङ्गस्य इत्यस्य प्रकृते अधिकारो वर्तते इति। सम्यक् कथयति तद्वशात् प्रत्यये परतः इति लभ्यते। एवं किल नाम अङ्गाधिकारे इदं सूत्रं पठितं वर्तते किम् उरुत् इति। सप्तमाध्यायस्य तृतीयपादस्य षट्षष्टिशतं सूत्रं वर्तते इत्युक्तमेव। चतुर्थपादस्य तृतीयस्य न चतुर्थपादस्य अङ्गस्य इति अधिकारस्तु षष्ठाध्यायस्य चतुर्थे पादे एव आरब्धो भवति आरम्भादेव। अस्तु अङ्गस्य इति कारणात् प्रत्यये परे इति लभ्यते इति भावः। कथयति प्रत्यये परतः एव अङ्गसंज्ञा विधानात् नाम अङ्गसंज्ञा तावता न सम्पन्ना भवति यावता प्रत्ययपरकत्वं न भवति। कस्माच्चित् शब्दस्वरूपात् परतः प्रत्ययः यावता न स्यात्। सम्यक् अतः प्रत्यये परतः इति अर्थः अत्र लभ्यते इति भावः। ततः सूत्रार्थः उच्यते अभ्यासऋवर्णस्य इत्यादिना इति। एवं खलु मूले सूत्रार्थः द्रष्टव्यः अभ्यासऋवर्णस्यात् स्यात् प्रत्यये परे इति। नाम अभ्यासे यः ऋवर्णः दृश्यते श्रूयते वा तस्य स्थाने अत् इति आदेशः भवति। कः आदेशः? अत्। मूले सूत्रार्थम् अवधानेन पश्यामः अभ्यासऋवर्णस्य नाम अभ्यासे यः ऋवर्णः वर्तते तस्य अत् स्यात्। तत्र सम्मेल्य एव सूत्रार्थं लिखितवान्
अत् स्यात् प्रत्यये परे, नाम प्रत्ययः यदा परतः भवति तदा। सम्यक् कथयति। अभ्यासऋवर्णात् क्षन्तव्यः, अभ्यासऋवर्णादेशस्य अकारस्य इति उक्तम्। आकारः नास्ति, अकारः वर्तते। यतोहि केन विधीयते? उरुत् इत्यनेन विधीयते। नाम अभ्यासे यः ऋवर्णः वर्तते तस्य स्थाने आदेशः जातः यः अकारः, कथयति तस्य, नाम तस्य अकारस्य उरण्डपरः इति रपरत्वम् इत्यर्थः। नाम उरण्डपरः इत्यपि अत्र प्रवर्तते इति भावः। एवं किल? तेन रपरत्वं भवति। तथा च कथयति कर्कृ ए इति स्थिते। एवं खलु? का स्थितिः आसीत् द्वित्वानन्तरम्? एधान् कृ कृ ए। इदानीम् अभ्यासः कः? द्वित्वे पूर्वखण्डः यः दृश्यते कृ इति सः अभ्यासः, तत्र ऋवर्णः यः वर्तते तस्य उरुत् इत्यनेन अदादेशः विधीयते। यतोहि उरुत् इत्यस्य यानि यानि निमित्तानि सन्ति तानि सर्वाणि अत्र वर्तन्ते। अभ्यास ऋवर्णः स्यात् प्रत्यये परतः इति, प्रत्यये परे इति। एवं किल? अतः कृ इत्यत्र ऋ इत्यस्य अ इति स च रपरसन् प्रवर्तते, अतः एषा स्थितिः लभ्यते। एधां कर्कृ ए इति स्थिते। सम्यक्। अस्याम् अवस्थायाम् अधुना तत्र पठितं सूत्रं स्मारयति अग्रिमं कार्यं कर्तुं। किं तद्? हलादिशेषः इति मूले उक्तं खलु। हलादिशेषः अभ्यासस्य आदिहल् शिष्यते, अन्ये हलो लुप्यन्ते इति खलु उच्यते। अभ्यासः कः अस्ति? कर्कृ इत्यनयोः कर् इति अभ्यासः वर्तते। केन सूत्रेण? पूर्वोऽभ्यासः। व्याख्याता कथयति रेफस्य निवृत्तिरिति भावः। नाम रेफः अत्र निवृत्तो भवति, क इत्येव अवशिष्यते। का स्थितिर्जायते? एधां क कृ ए इति स्थितिः तत्र लभ्यते। एधां क कृ ए इति हलादिशेषः इत्यस्य प्रवृत्त्या एतावत् लब्धम्। सम्यक्। अग्रे अत्र ककारस्य चकारः कर्तव्यः वर्तते, परन्तु तदर्थं सूत्रमेकं पठिष्यते। तत् किं? कुहोश्चुः इत्याख्यं सूत्रम् अग्रे पठनीयं वर्तते। परन्तु ततः अपि पूर्वं तत्र अस्माभिः उरुत् इत्यत्र दलप्रयोजनविषये चर्चा कर्तव्या वर्तते। तत्र यदि प्रत्यये परे इति नोच्येत तर्हि का पत्तिः इति विचारणीयमस्ति। तदेव कथयति अग्रे प्रत्यये किम् इति। प्रत्यये इति कुतः उच्यते? मूले उक्तं खलु, मूले पृच्छ्यते खलु प्रत्यये इति किम्। इतः परं नाम प्रत्यये इति किम् इति इत्यत्र प्रत्यये इत्यस्य प्रयोजनं वक्तुं वव्रश्च इति यद्रूपं साध्यमानं वर्तते। यद्यपि दशगणिक्रमे तु सः धातुः अग्रे पठिष्यते। एवं खलु ओवर्श्चुच्छेदने इति। परन्तु अयं विचारः यः इतः अग्रे अस्माभिः अधुना श्रूयमाणश्च यः वर्तते, सः सर्वोऽपि विचारः अस्माभिः सकृत् अत्सन्धिप्रकरणपठनारम्भे अथवा प्रकरणपठनवेलायाम् अचः परस्मिन् पूर्वविधौ इत्यत्र पठितः वर्तते। नाम अयं विचारः तत्र सकृत् अस्माभिः स्फुटीकृतः वर्तते, स्पष्टः कृतः वर्तते। अतः यैस्तावत् अवधानेन तत्र पाठः श्रुतः स्यात् तस्य तु अत्र जायमानं सर्वमपि कार्यं सम्पन्नप्रायम् इत्येव तत्र चिन्तनीयं। यतोहि एते सर्वेपि विचाराः, वव्रश्च इति क्रियापदस्य सामान्यतया सिद्धिः
पुनश्च अल्विधावपि स्थानिवद्भावः भवति तदर्थम् अचः परस्मिन् पूर्वविधौ इत्यस्य सूत्रस्य आरम्भः इति सप्रयोजनम् अस्माभिः तत्र पठितम्। एवं खलु। अतः तत्र उच्यते प्रत्यये किमिति इति प्रश्नः उपस्थापितः वर्तते। व्याख्याता कथयति अङ्गेन एव प्रत्ययस्य आक्षिप्तत्वात् प्रत्यये परतः इति किमर्थम् इत्यर्थः। नाम अङ्गेन एव प्रत्ययस्य आक्षेपात् अर्थः लभ्यते खलु। तथापि विशेषेण सूत्रार्थकरणवेलायाम् अङ्गाक्षिप्तं प्रत्ययं पुरस्कृत्य प्रत्यये परे इति विशेषेण कुतः उक्तम्। नापि उच्यते स्म चेदपि प्रत्ययपरकत्वलाभः भवति स्म एव किल। अतः प्रत्यये इति वक्तव्यस्य अपेक्षा का अस्ति इति चेत् उच्यते वव्रश्च इत्यत्र अपेक्षा अस्ति। वव्रश्च इत्यस्य प्रकृते नूनमेव अपेक्षा वर्तते। तत्कथं तज्ज्ञास्यते तदा यदा वयं सकृत् वव्रश्च इत्यस्य प्रयोगस्य रूपसिद्धिं ज्ञास्यामः। एषा च रूपसिद्धिः अतीव विस्तरेण अचः परस्मिन् पूर्वविधौ इति सूत्रपाठनसमये अपि अथवा इति सूत्रस्य श्रवणसमये अपि अस्माभिः सूक्ष्मतया ज्ञाता स्यादेव इति अहम् अनुमिनोमि। भवतु कथयति ओवृश्चूच्छेदने इति नाम धातुं स्वीकरोति। धातुः वर्तते अत्र ओवर्श्चू इति। सम्यक् तस्य किम् अवशिष्यते व्रश्च इत्येव अवशिष्यते। ओकारस्य तु इतिसंज्ञया लोपो भवति। ऊकारश्च अपि तत्र न तिष्ठति, तस्यापि लोपः भवति। व्रश्च इत्येव नाम चकारान्तत्वेन अयं धातुः तत्र स्वीक्रियते इति भावः। सम्यक् कथयति लिटि लिट्लकारो भवति। ओव्रश्च अथवा व्रश्च लिट् कथयति णलि नाम परस्मैपदानां णलतुस्तु स्थलतु च णल्वमाः इत्यनेन लिटः स्थाने णल् भवति। व्रश्च अ द्वित्वं व्रश्च व्रश्च अ एवं किल। ततः कथयति लिट्यभ्यासस्य उभयेषाम् इति अभ्यासरेफस्य सम्प्रसारणं ऋकारः। व्रश्च व्रश्च अ इति खलु स्थितिः लब्धः वर्तते अस्माकं सविधे। तत्र अभ्यासः नाम कः व्रश्च इति अभ्यासो भवति। एवं खलु। तत्र विद्यमानः यः रेफः तस्य सम्प्रसारणवर्णत्वेन कः लभ्यते ऋकारः नाम ऋवर्णः तत्र सम्प्रसारणरूपः भवति। एवं खलु। का स्थितिः जायते व ऋ ऋ अर्थात् तदेव अयु ऋ लृ ऋ इति व ऋ अ श्च व्रश्च अ नाम अणलः अनुबन्धलोपं विधाय अ इति अवशिष्यते। सम्यक्। ततः पूर्वरूपं भवति। ऋकार अकारयोः ऋ इत्येव पूर्वरूपत्वेन लभ्यते। सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवति। पूर्वं पठितं वर्तते। अतः वृश्च व्रश्च हलादिशेषः अभ्यासस्य आदिहल् शिष्यन्ते अन्यहलो लोप्यन्ते। वृ व्रश्च अ सम्यक्। तदनन्तरं वृ व्रश्च अ इत्यवस्थायाम् उरुत् इति किञ्चन विधानं यदस्माभिः अधुनैव पठितं नाम उः स्थाने अत् वृ व्रश्च अ इत्यस्यां स्थितौ खलु स्मः वयम्। अतः अभ्यासस्य यः ऋवर्णः वर्तते तस्य रपरत्वं विधीयते। का स्थितिः लभ्यते
वृ वृश्च अ इति आसीत् खलु स्थितिः। व अर् नाम ऋ स्थाने अर् इति जातः। वर् वृश्च अ, वरवृश्च अ इत्यवस्थायां पुनः हलादिशेषः। यदि पूर्वमत्र सकृतः हलादिशेषः नोक्तः, मया स्पष्टतार्थं भवतां पुरतः स्थापितः। कथयति रपरत्वं हलादिशेषः। हलादि नाम पुनः हलादिशेषाः इति विधानं यत् कृतं तस्य विधानानन्तरं तत्र नाम व इति अवशिष्यते। ववृश्च अ मेलनेन वव्रश्च इति रूपं सिद्धं भवति। एषा प्रक्रिया अथवा एषा रूपसिद्धिः या वर्तते, सा रूपसिद्धिः सूक्ष्मतया बुद्धौ स्थापनीया। यतोहि वयम् उरुत् इत्यस्मिन् सूत्रे प्रत्यये इति अङ्गाक्षिप्तत्वात् यः अर्थः साक्षात् उक्तः सूत्रार्थकरणसमये, सः कुतः उक्तः वर्तते, तस्य किं प्रयोजनम् इति पठन्तः स्मः। सम्यक्। अग्रे कथयति अत्र अभ्यासऋवर्णस्य रेफस्थानिकस्य, एवं खलु अभ्यासे यः ऋवर्णः वर्तते सः कीदृशः वर्तते, रेफस्थानिकः वर्तते। नाम रेफः स्थाने यस्य सः रेफस्थानिकः। रेफस्थानिकस्य सम्प्रसारणस्य नाम रेफस्थानिकः यः ऋवर्णः वर्तते सः सम्प्रसारणभूतः वर्तते खलु। यतोहि सोऽपि तत्र रेफस्य स्थाने आगतः वर्तते, एवं किल। रेफः स्थानीयस्य, सः रेफस्थानी, सः कः ऋकारः, यस्य स्थाने उरुत् इत्यनेन अर् इति आदेशः कृतः पश्चात्। कथयति रेफस्थानिकस्य सम्प्रसारणस्य यः उरुदत्वसम्पन्नः अकारः, नाम सम्प्रसारणत्वेन तत्र ऋवर्णः लब्धः खलु, तस्य स्थाने उरुत् इत्यनेन सूत्रेण यः अकारः सम्पन्नः रपरस्सन् आगतः सः, एवं खलु। व व्रश्च अ इत्यत्र उच्यमानमस्ति इदं सर्वमपि। वर व्रश्च अ इत्यत्र उच्यमानमस्ति इदं सर्वमपि। यतोहि ऋ वर्णस्य रेफस्य ऋ इति आगतं वर्तते, ऋ इत्यस्य च अर् इति जातं वर्तते इति स्मर्तव्यं। सम्यक्। रेफस्य स्थाने अ इत्येव, परन्तु स च रपरसन् प्रवृत्तः वर्तते इति भावः। कथयति रेफस्थानिकस्य सम्प्रसारणस्य यः उरुदत्वसम्पन्नः अकारः तस्य अचः परस्मिन् इति स्थानिवत्वेन सम्प्रसारणतया, अचः परस्मिन् पूर्वविधौ कोऽर्थः, परनिमित्तः अजादेशः स्थानिवत् स्यात्। स्थाने भूतात् अचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति खलु उच्यते, एवं किल। अतः तदेव नाम कथयति अचः परस्मिन् इति स्थानिवत्वेन सम्प्रसारणतया, नाम स्थानिवत्वेन तस्मिन् अकारे सम्प्रसारणत्वधर्मः प्रविशति, ऋधर्मः प्रविशति। परन्तु अत्र स्थानिवद्भावः कदा सम्भवः, नाम परनिमित्तः अजादेशः सः स्यात्। परतः अत्र अचः स्थाने कः आदेशः जातः वर्तते, ऋस्थाने अति इति आदेशः जातः वर्तते रपरस्सन्, प्रत्ययं परतः विद्यमानं निमित्तीकृत्य। सः प्रत्ययः कः, णल् इति प्रत्ययः, यः च तिपः स्थाने आगतः वर्तते। तदर्थमेव प्रत्यये परे इति उक्तं, नाम णलि इति प्रत्यये परतः। सम्यक्। यतः तन्निमित्तः एव यदा अत्र अचः आदेशः भवति तदैव प्रकृते अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावः भवति। स्थानिवद्भावेन अस्मिन् अकारे ऋधर्मः कुतः आनयः तत् कथयति सम्प्रसारणतया। तस्मिन् परे वकारस्य नाम वव्रश्च अ इत्यत्र यः वकारः वर्तते तस्य सम्प्रसारणमिति निषेधान्न सम्प्रसारणमिति स्थितिः। इति निषेधबलात् पुनः सम्प्रसारणं न भवति इति अत्र स्थितिः भवति इति। सम्यक्। वस्तुतः अत्र तदेव, नाम अचः परस्मिन् पौरुविधौ इत्यस्य सूत्रस्य प्रवृत्तिः भवेत्, तदर्थं प्रत्यये इत्युच्यते।
प्रत्यये इति यदि न स्यात् तर्हि तु अल्विधौ अपि स्थाने उद्भावस्य उदाहरणत्वेन प्रकृते बव्रश्च इति न स्वीकर्तुं शक्येत। ऊरश्च इति सम्प्रसारण द्वारा अनिष्टं रूपम् अत्र लभ्येत। सम्यक्। अत्र इतोपि एतावन्तं विषयं संस्मृत्य अग्रे सैद्धान्तिकं विचारं करिष्यामः, स्पष्टतां सर्वामपि प्राप्स्यामः। अद्यतनपाठे तावत् अत्रैव अस्माभिः उपसंहरणं क्रियते अद्यतनपाठस्य। श्रौत्रार्हन्ति चणैर्वुण्यैर्महर्षिभिर्हर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयितेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च भुहादिप्रकरणस्यास्य अस्माकं क्रमे ऊनचत्वारिंशः पाठः अथवा 29 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।